रं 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 रक्तवर्णं दिनकरवदनं त्रिष्टदष्टाकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तमेतालमेद्यं रं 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 राक्षशान्तं सकलदिशयशं रामदूतं नमामि खं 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 खङ्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खङ्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धियोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अनत्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं सं शं साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं शं शं सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं शं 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 सावधानं सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 हण्टहासं सुरवरनिलयम् ऊर्ध्वरोमकरालं हं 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 हंसहंसं सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं त्रिष्टदष्टाकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तमेतालमेद्यं रं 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 राक्षशान्तं सकलदिशयशं रामदूतं नमामि खं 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 खङ्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खङ्गरूपं त्रिभुवननिलयं
निलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धियोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अनत्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं सं शं साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं शं शं सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं शं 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 सावधानं सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 हण्टहासं सुरवरनिलयम् ऊर्ध्वरोमकरालं हं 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 हंसहंसं सकलदिशयशं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं त्रिष्टदष्टाकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तमीतालमेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खङ्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खङ्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धियोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अनत्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं सं शं साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं शं शं सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयं
शङ्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं शं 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 सावधानं सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशीनयनं रम्यगम्भीरभीमं हं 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 हण्टहासं सुरवरनिलयम् ऊर्ध्वरोमकरालं हं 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 हंसहंसं सकलदिशयशं रामदूतं नमामि।